यदा, यदा हि धर्मस्य ग्लानिर्भवति भारत अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशायच च दुष्कृता धर्म संस्थापनाथाय युगे युगे जय श्री कृष्ण वसुदे वसुतन्देवं कंसचाडूरमर्दनं देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुं श्रीकृष्णो वन्दे जगद्गुरुम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सञ्जय उवाच तन्त कृपयाविष्टमश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यमुवाच मधुसूदनः श्रीभगवानुवाच उतस्त्वाकशमिदं विषमे समुपस्थितम् अनाजुष्टर्गमकीर्तिमर्जुन क्लब्यम्मा स्मक पाथ नई तयुप्य से क्षुद्रम हृदय दौर्बल्यं त्यक्त अर्जुन उवाच कथम भीष्मे द्रोण मधुसूदन इषुभि प्रतियोच्यामि पूजार्हा वरिषुदन गुरू न हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपीह लोके हत्वार्थकामास्तु गुरू निहैव भुञ्जी

न हि प्रपश्यामि ममापनुद्यादच्छोकमुत्सोषणमिन्द्रियाणाम् अवाप्य भूमाव राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषिकेशङ्गुडाकेशः परन्तप न योच्य इति गोविन्दमुक्त्वा तूष्णीं बभुवः तमुवाच ऋषिकेशः केश प्रहसन्निवभारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांशभाषसे गतासु न गताशुं पण्डिताः न त्वेवाहं जातुना सन्न त्वन्ने मे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् देहे कौमारं तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रास्पर्शास्तु कौन्ते अशीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तितास्ति तिक्षस्व भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षव समदुखसुखंधीर सोमृत्वाय कल्पते विद्यते सो विद वि सत उभर दृष्टोतस्वोस्तर्शि अविनाशित तुय सर्विदत

उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा भूत्वा भविता वा न भूयः अयो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनन्नित्यं ययेन मजमव्ययम् कथं स पुरुषः पार्थगङ्गातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय गृह्णाति तथा शरीराणि विहाय जीर्णान्य शयाति नवानि देहि नैनञ्छिन्दन्ति नै शस्त्राणि नैनन्दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योयमदहयोऽयमक्लेद्यो शोष्य च नित्यः सर्वगतस्थाणुरचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनन्नित्यजातन्नित्यं वा मन्यसे मृतम् थापित्वं महाबाहो नैवम शोचितु मर्हसि जातस्य हि ध्रुवो मृत्युरु ध्रुवं जन्म मृतस्य च तस्माद परिहार्येर्थे न त्वं शोचितु मर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनितनान्येव नान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति तथैव चान्यः आश्चर्यवत् चैनमन्यशृणोति श्रुत्वाप्येन चैव कश्चित् देही नित्यमवध्योयन् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं चाहित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते वयाद्रणाद् परतमंशन्ते त्वां महारथाः बहुमतो भूत्वा यास्य अवाचवादांस वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यन्ततो दुःखतरन्नु किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा वा वोक्षसे महि तस्मादुतिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुखे समे कृत्वा लाभा लाभ जया जय तथो युद्धा युज्यस्व नैवं पापम वाप्स्यसि येषा ते विहिता बुद्धिर्योगे तु मां श्रृणु बुद्ध्या युक्तो यया पार्थ नेहाविक्रमणा न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भया व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखाय बुद्धयो व्यवसायिना यामिमा प्रवदन्त्य विपश्चितः वेदवादरतापार्थनान्यदस्तीति वादिनः कामात्मान स्वर्गपरा जन्म कर्म फल प्रदा प्रिया विशेष प्रति ैश्वर्यप्रसक्तानां तया परितचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदा निष्त्रैगुणयो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवा यावानर्थदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोस्त्व कर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वयि योग उच्यते दूरेण य वरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्वित्सा कृपणा फलहेतवः

तदागन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्र श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रवाशेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पाथमनोगतान् आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमना सुखेषु विगतः स्पृह वीतरागभयक्रोधस्थितधीर्मुनिरुच्यते यः सर्वत्रा न विस्नेहस्तत्तत्प्राप्य नाभिनन्दति न प्रज्ञा प्रतिष्ठिता यदा संहरते चायङ्कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य तत्परं दृष्ट्वा निवर्तते यत तो ह्यौंते युर से पश्चिता इंद्रिया प्रमाथी हरि प्रसव मन तर्वाणी संयम युक्तासी मर पशे यसेन्द्रिया तस् प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयत शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरता तदस्य हरति प्रज्ञां वायुर्नावमिवाम्बसि तस्माद्स्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थे व्यस्तस्य प्रज्ञाप्रतिष्ठिता यानिषा सर्वभूतानां तस्यां जागरति संयमि यस्यां जागृति भूतानां निशा निषापश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमाँसरति निष्पृहः निर्ममो निरहङ्कारस्य शान्तिमधिगच्छति ्रामी स्थितिः पार्थनैना प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम ध्याया ओम श्री कृष्णार्पणमस्तु योगेशं सच्चिदानंदं वासुदेवं प्रि धर्म संस्था वीर कृष्ण वंदे श्री श्रीकृष्ण वंदे जगद्गु जय श्री कृष्ण श्रीगुरुचरण सरोजर ज निजमनुमुकुरु सुधारि वरणौ रघुवर विमलजसु जोदाय तनु जानिके सुमिरौ पवन कुमार बलबुधि विद्या मोहि हरं कलेस विकार। जय हनुमान ज्यान सागर जय कपि सती मुलोकौजागर रामदूत अतुलित बलधामा अंजनी पुत्र पवन सुतनामा महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन परन विराज सुबेसा कानन कुंडल कुञ्चित केसा हाथ वज्र औ ध्वजा विराजे कांधे मूज जने साजे शंकर सुवन केसरी नंदन तेज प्रताप महा जगवंदन विद्यावान पुनीयति चातुर राम काज करिवे को आतुर प्रभु चरित्र सुनिवे रसिया राम लखन मन बसिया सूक्ष्म रूप धरिही दिखावा विकट रूप धरि रूप धरि असुर संहारे राम चंद्र के काज लाय लखन श्री लाए रघुपति की बहुत बड़ाई तुम मम प्रिय भरत सम भाई सहस बदन तुम रोजस गावे अस कही श्रीपति कंठ लगावे सनकादिक मुनि सा नारद सारद सहित अलीसा जम कुबेर दिक्पाल जहाँ ते कभी को विद सके कै कहाँ ते तुम उपकार सुग्री बही की नाराम मिलाय राजपद दीना तुमरो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन पर भानु ली जोता ही मधुर फल जानू प्रभु मुद्रिका मेली मुख मही जलधिलांग गए अचरज नानी दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे देते राम दुआरे तुम रखवारे बोतना आज्ञा बिनु पैसारे सब सुख ल तुम्हारी सरना तुम रक्षक काहू को डर आपन तेज सं तीनों लोग हाकते भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे ना रोग हरे सब पीरा जपत निरंतर हनुमत वीरा संकट ते हनुमान छुड़ावे मन क्रम वचन ध्यान जोलावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे अमित जीवन फल पावे जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदार रहो रघुपति के दासा तुम्हारे भजन राम को पावे जन्म जन्म के दुख विसरावे अंत काल रघुबर पुर जाई जहाँ जन्म हरि भक्त कहाई और देवता चितन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल जय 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 हनुमान गुसाई कृपा की नाई जो सद्वार पाठ कर कोई छूट हि महा सुख होई जो यह पढ़े हनुमान चलीसा होय सिद्धि साखी गौरीसा तुलसीदास सदा चेरा की जय नाथ हृदय महडेरा पवन तनय संकट मंगल मूरति रूप रामलखन सीता सहित हृदय सुर सुरभूप सियावर रामचन्द्र की जय पवन सुत हनुमान की जय उमापति महादेव की जय